दशमस्कन्धः अथ द्वाविंशोऽध्यायः 22nd chapter रागं भूपालम्। श्रीशुक उवाच हेमन्ते प्रथमे मासी नन्दव्रजकुमारिकाः चेरुर्हविष्यं भुञ्जानाः कात्यायनी अर्चनव्रतम् आप्लुत्यापसिकानिन्ध्या चलाते चोदिते अरुणे कृत्वा प्रकृतिं प्रतिकृतिं देवीमानर्चुः नृपसैकतीं गन्धैर्माल्ये सुरभिभिः बलिभिः धूपदीपकैः उच्चावचैः चोपहारैः प्रवाल फलतण्डुलैः कात्यायनि महामाय महायोगिनी अधीश्वरी नन्दगोपसुतं देवी पतिं मे कुरुते नमः इति मन्त्रं जपन्त्यस्ताः पूजां चक्रुः कुमारिकाः एवं सम्प्रतं चेरुः कुमार्य कृष्णचेतसः भद्रकालीं समानर्चुः भूयानन्दसुतः पतिः उषसि उत्थाय गोत्रे स्वैः अन्योन्याबद्धबाहवः कृष्णमुच्चे जगुर्यान्त्यः कालिन्द्यां स्नातुमन्वहम् नद्यां कदाचिदागत्य तीरे निक्षिप्य पूर्ववत् वासांसि कृष्णं गायन्त्यः विजगृः सलिले मुदा भगवादभिप्रेत्य कृष्णो योगेश्वरेश्वरः पयस्यैरावृतस्तत्र गतः तत्कर्मसिद्धये तासां वासांस्युपादाय नीपमारुह्य सत्वरः असद्भिः प्रहसन् बालैः परिहासम् उवाचः अत्रागत्य बलाकामं स्वं स्वं वास प्रगृह्यताम् सत्यं ब्रवाणि नो नन्म यद्यूयं व्रतकर्षिताः न मय्योदितपूर्वं वा अनृतं तदिमे विदुः एकैकशः प्रतीच्छध्वं सहैवोढुं सुमध्यमाः तस्य दक्ष्वेदं दृष्ट्वा गोप्यः प्रेम परिप्लुताः क्रीडिता प्रेक्ष च अन्योन्यं जातः सा न निर्ययुः एवं ब्रुवति गोविन्दे नर्मणा आक्षिप्तचेतसः आखण्डमग्नाशीतो वेपमानाः तमब्रुवन् मानयं भो कृतास्त्वान्तु नन्दगोपसुतं प्रियं जानीमः अङ्गव्रजश्लाघ्यं देहि वासांसि वेपिताः श्यामसुन्दरा ते दास्यः करवामतवोदितं देहि वासांसि धर्मज्ञानोक्षेद्राज्ञे ब्रुवामहे श्रीभगवानुवाच भवत्यो यदि मे दास्यः मयोक्तं वा करिष्यथ अत्रागत्य स्ववासांसि प्रतीक्षन्तो शुचिस्मिताः ततो जलाशयात् सर्वा दारिकाशेतवेपिताः पाणिभ्यां योनिमाच्छाद्य प्रोतेरुः शीतकर्षिताः भगवान् आहता वीक्ष्य शुद्धभावः प्रसादितः स्कन्धे निधाय वासांसि प्रीतः प्रोवाच सस्मितम् यूयं विवस्त्राय तपो धृतव्रता व्यगाहत एतत्तदु देवहेलनं बद्ध्वाञ्जलिं मूर्ध्यपनुक्तये हसः कृत्वा नमोधोपसनं प्रगृह्यताम् इत्यच्युतेनाभिहिता व्रजाबला मत्वा विवस्त्रा प्लवनं व्रतच्युतिम् तत्पूर्तिकामाः ददशेषकर्मणां साक्षात् कृतं नेमुः अवध्यमृग्यतः तास्तथा वनता दृष्ट्वा भगवान् देवकीसुतः वासांसि दाभ्यः प्रायच्छत् करुणः तेन तोषितः दृढं प्रलब्धास्त्रपया च पिताः प्रस्तोभिता क्रीडनावच्चकारिताः
वस्त्राणि चैवापगतान्यथाप्यमुं तानाभ्यसूयन् प्रियसङ्गनिर्वृताः परिधाय स्ववासांसि प्रेष्ठसङ्गमसज्जिताः गृहीतचित्ता नो चेलुः तस्मिन् लज्जायते क्षणाः तासां विज्ञाय भगवान् स्वपादस्पर्शकाम्यया धृतव्रतानां सङ्कल्पम् आह दामोदरो बलाः संकल्पो विदितः साध्यः भवती नामदर्शनं मयानुमोदितः सोऽसौ सत्यो भवितुमर्हति न मय्यावेशितधियां कामकामाय कल्पते वर्जिता क्वथिता धाना प्रायो बीजाय नेष्यते याता बलाव्रजं सिद्धा पयेमारंस्य दक्षपाः यद् उद्दिश्य व्रतमिदं चेरुः आर्यार्चनं सतीः श्रीशुक उवाच इत्यादिष्टा भगवता लब्धकामा कुमारिकाः ध्यायन्त्यः तत्पदाम्बोजं कृष्णान् विविशुर्व्रजम् अथ गोपैः परिवृतः भगवान् देवकीसुतः वृन्दावनात् गतो दूरं चारयन् सहाग्रजः निदाघार्कात्तपेतिग्ने छाया विस्वाभिरात्मनः आतपत्रायितान् वीक्ष्य द्रुमानाः व्रजौकसः हे स्तोककृष्णा हे अंश श्रीरामन् सुबलार्जुना विशालर्षभ तेजस्विन् देवप्रस्तवरूथपा पश्यत एतान् महाभागान् परार्तिकान्तजीवितान् वातवर्षातपहिमान् सहन्तो वारयन्ति नः अहो येषाम्बरं जन्म सर्वप्राणि उपजीवनं सुजनस्येव येषां वै विमुखा यान्ति नार्थिनः पत्रपुष्पफलच्छाया मूलवल्कलदारुभिः गन्धनिर्यासभस्मास्ते तोक्पै कामान् वितन्वते एतावज्जन्म साफल्यं देहिनामिह देहिषु प्राणैः अर्थैर्धियां वाचा श्रेय एवाचरेत् सदा इति प्रवालस्तबकफलपुष्पदलोत्करैः तरूणां नम्रशाखानागा मध्येन यमुनां गतः तत्र गागा पाययित्वापः सुमिष्टा शीतला शिवाः ततो नृपस्वयं गोपाः कामं स्वातुपकुर्जनं तस्या उपवने कामं चारयन्तः पशून् नृप कृष्णरामामुपागम्य क्षुधार्ता इदमब्रुवन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गोपीवस्त्रापहारो नाम द्वाविंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।